एकादशस्कन्धम् अतः प्रथमोऽध्यायः रागं नाटै श्रीबादरायणिर्वाच कृत्वा दैत्यवदं कृष्णः स रामो यदुर्वृतः भुवोऽवतारयद्वारं जविष्टं जनयन् कलिम् कोपिदासु बहुपाण्डुसुदासपत्नैः दुर्द्यूतैल नखचग्रहणादिविस्तान कृत्वा निमित्तमितरेतरतः समेतान् हत्वा नृपानिरहरक्षितिभारमीशः भूभारराजपृतनायदुर्निरस्य गुप्ते स्वबाहुभिरचिन्तयदप्रमेयः मन्येवने ननु गतो व्यगतं हि भारम् यद्यादवं कुलमहो अविशक्यमास्ते नैवान्यतः परिभवोऽस्य भवेत् कथञ्चित् मत्संश्रयस्य विभवो नहनस्य नित्यम् अन्तःकलिं यदि कुलस्य विधाय वेणुः तम्बस्य वह्निमिव शान्तिं पैमि धाम एवं व्यवसितो राजन् सत्यसङ्कल्प ईश्वरः शापव्याजेन विप्राणां सञ्जग्रे स्वकुलं विभुः स्वमूर्त्यालोकलावण्य निर्मुक्त्यालोचनं नृणाम् दीर्भिस्ता स्मरतां चित्तं वदेहितान् ईक्षतां क्रियाः आच्छिद्य कीर्तिं शुश्लोकां वितत्य ह्यञ्जसामुको तमोनया तरिष्यन्तीति यगात् स्वं पदमीश्वरः राजोवाच ब्रह्मण्यानावधान्यानां नित्यं वृद्धोपसेविनां विप्रशापः कथमभूत् वृष्णीनां कृष्णचेतसां यन्निमित्तसवेशापो यादृशो द्विजसत्तमः कथमेकात्मना भेद एकात्मनां भेद एतत् सर्वं वदस्व मे श्रीशुकोवाच बिभ्रद्वपुस्तकलसुन्दरसन्निवेशं कर्माचरन् सुमङ्गलमप्तकामः आस्थाय दाम रममाण उदारकीर्तिः संहर्तुमेच्छतकुलं स्थितकृत्यशेषः कर्माणि पुण्यनिवहानि सुमङ्गलानि गायज्जगत्कलिमलापहराणि कृत्वा कालात्मनानि वसदा यदुदेवगेहे पिण्डारकं समगमन् मुनयो निसृष्टाः विश्वामित्रोऽसितः कण्वः दुर्वासा भृगुरङ्गिरा कश्यपो वामदेवः अत्रिः वसिष्ठः नारदादयः क्रीडन्तः तानुपव्रज्य कुमाराय यदुनन्दनाः उपसङ्गृह्य पप्रच्छुः अविनीता विनीतवत् ते वेषयित्वा स्त्रीवेषैः साम्बं जाम्बवती सुतम् एषा पृच्छति वो विप्रान् धर्मज्ञी असि ते क्षणा प्रष्टुं विलज्जति साक्षात् प्रभूता मोघदर्शनाः प्रसूष्यन्ति पुत्रकामा किं स्मृत सज्जनयिष्यति एवं प्रलब्धा मुनयः तानूचुः कुपिता नृप जनयिष्यति वो मन्दा मुसलं कुलनाशनं तच्छ्रुत्वा सन्त्रस्ता विमुच्य सहसोदरं साम्बस्य दर्शुः तस्मिन् मुसलं कल्वयस्मयन् किं कृतं मन्दभाग्यैः न किं वदिष्यन्ति नो जनाः इति विह्वलिता गेहा नादाय मुसलं ययुः तच्छोपनीय सदसि परिम्लानमुखश्रियः राज्ञ आवेदयान् चक्रुः सर्वयादवसन्निधौ श्रुत्वा मोघं विप्रशापं दृष्ट्वा च मुसलं नृप विस्मिता भयसन्त्रस्ता बभूवुर्द्वारकौकसः तच्छूर्णयित्वा मुसलं यदुराजस्य आहुकः समुद्रसलिले प्रासिल्लोकं शास्यावशेषितम् कश्चिन्मत्स्योग्रसील्लोकं चूर्णानि तरलैस्ततः उह्यमानानि वेलायां लग्नानि आसन् किलैरकाः मत्स्यो गृहीतो मत्सज्ञैः जालेनान्ये सहार्णवे तस्य उदरगदं लोकं न स्वशल्ये लुब्धको करोत् भगवान् यात सर्वार्थ ईश्वरोऽपि तदन्यदा कर्तुं नैच्छद् विप्रशापं कालरूपी अन्वमोदत इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायाम् एकादशस्कन्धे प्रथमोऽध्यायः। श्रीहरये नमः श्रीहरये नमः श्रीहरये नमः। सर्वत्र गोविन्द नाम संकीर्तनं गोविन्द गोविन्द।
प्रेमिकेन्द्र सद्गुरुनाथ महाराज की जय।